तत्सत्परं पश्चादहं यदेतच्च यो वसिष्येत सौम्यहं रीतेरथं यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायां यथा भासो यथा तमः यथा महान्ति भूतानि भूतेषु चावचेष्वनु प्रविष्टानि तथा तेषु न तेष्वहम् एतावदेव जिज्ञास्यम् तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा एतन्मतं समाधिष्ठ परमेण समाधिना एतन्मतं समाधिष्ठ परमेण समाधिना भवान् कल्पविकल्पेषु न विमुह्यति कैचित् भवान् कल्पविकल्पेषु न